तथातरं महेरणाय चक्षसे यो वस्तिवतमारङ्गामामभों यस्य क्षयाय जन्वताम् आभोजन यथा जनः आद्रां यः करणीं यस्तिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावहम् आद्रां यः करणीं यस्तिं पिङ्गलाज्यनास्नभयामि वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्मृते ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः आज्यनास्नापयामि ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसोः सूर्यस्य